स्फुरद्गण्डाभोग प्रतिफलितताटङ्कयुगलम् चतुश्चक्रं मन्ये तव मुखमिदं मन्मथरथं यमारुह्य द्रुह्यत् अवनिरथमर्केन्दुचरणौ महावीरो मारः प्रमथपतये सज्जितवते स्फुरद्गण्डाभोग प्रतिफलितताटङ्कयुगलम् चतुश्चक्रं मन्ये तव मुखमिदं मन्मथरथं यमारुह्य द्रुह्यत् अवनिरथमर्केन्दुचरणौ महावीरो मारः प्रमथपतये सज्जितवते स्फुरद्गण्डाभोग प्रतिफलितताटङ्कयुगलम् चतुश्चक्रं मन्ये तव मुखमिदं मन्मथरथं यमारुह्य द्रुह्यत् अवनिरथमर्केन्दुचरणौ महावीरो मारः प्रमथपतये सज्जितवते स्फुरद्गण्डाभोग प्रतिफलितताटङ्कयुगलम् चतुश्चक्रं मन्ये तव मुखमिदं मन्मथरथं यमारुह्य द्रुह्यत् अवनिरथमर्केन्दुचरणौ महावीरो मारः प्रमथपतये सज्जितवते स्फुरद्गण्डाभोग प्रतिफलितताटङ्कयुगलम् चतुश्चक्रं मन्ये तव मुखमिदं मन्मथरथं यमारुह्य द्रुह्यत् अवनिरथमर्केन्दुचरणौ महावीरो मारः प्रमथपतये सज्जितवते स्फुरद्गण्डाभोग प्रतिफलितताटङ्कयुगलम् चतुश्चक्रं मन्ये तव मुखमिदं मन्मथरथं यमारुह्य द्रुह्यत् अवनिरथमर्केन्दुचरणौ महावीरो मारः प्रमथपतये सज्जितवते स्फुरद्गण्डाभोग प्रतिफलितताटङ्कयुगलम् चतुश्चक्रं मन्ये तव मुखमिदं मन्मथरथं यमारुह्य द्रुह्यत् अवनिरथमर्केन्दुचरणौ महावीरो मारः प्रमथपतये सज्जितवते स्फुरद्गण्डाभोग प्रतिफलितताटङ्कयुगलम् चतुश्चक्रं मन्ये तव मुखमिदं मन्मथरथं यमारुह्य द्रुह्यत् अवनिरथमर्केन्दुचरणौ महावीरो मारः प्रमथपतये सज्जितवते
प्रतिफलितताटङ्कयुगलम् चतुश्चक्रं मन्ये तव मुखमिदं मन्मथरथं यमारुह्य द्रुह्यत् अवनिरथमर्केन्दुचरणौ महावीरो मारः प्रमथपतये सज्जितवते स्फुरद्गण्डाभोग प्रतिफलितताटङ्कयुगलम् चतुश्चक्रं मन्ये तव मुखमिदं मन्मथरथं यमारुह्य द्रुह्यत् अवनिरथमर्केन्दुचरणौ महावीरो मारः प्रमथपतये सज्जितवते स्फुरद्गण्डाभोग प्रतिफलितताटङ्कयुगलम् चतुश्चक्रं मन्ये तव मुखमिदं मन्मथरथं यमारुह्य द्रुह्यत् अवनिरथमर्केन्दुचरणौ महावीरो मारः प्रमथपतये सज्जितवते स्फुरद्गण्डाभोग प्रतिफलितताटङ्कयुगलम् चतुश्चक्रं मन्ये तव मुखमिदं मन्मथरथं यमारुह्य द्रुह्यत् अवनिरथमर्केन्दुचरणौ महावीरो मारः प्रमथपतये सज्जितवते स्फुरद्गण्डाभोग प्रतिफलितताटङ्कयुगलम् चतुश्चक्रं मन्ये तव मुखमिदं मन्मथरथं यमारुह्य द्रुह्यत् अवनिरथमर्केन्दुचरणौ महावीरो मारः प्रमथपतये सज्जितवते स्फुरद्गण्डाभोग प्रतिफलितताटङ्कयुगलम् चतुश्चक्रं मन्ये तव मुखमिदं मन्मथरथं यमारुह्य द्रुह्यत् अवनिरथमर्केन्दुचरणौ महावीरो मारः प्रमथपतये सज्जितवते स्फुरद्गण्डाभोग प्रतिफलितताटङ्कयुगलम् चतुश्चक्रं मन्ये तव मुखमिदं मन्मथरथं यमारुह्य द्रुह्यत् अवनिरथमर्केन्दुचरणौ महावीरो मारः प्रमथपतये सज्जितवते स्फुरद्गण्डाभोग प्रतिफलितताटङ्कयुगलम् चतुश्चक्रं मन्ये तव मुखमिदं मन्मथरथं यमारुह्य द्रुह्यत् अवनिरथमर्केन्दुचरणौ महावीरो मारः प्रमथपतये सज्जितवते स्फुरद्
गण्डाभोग प्रतिफलितताटङ्कयुगलम् चतुश्चक्रं मन्ये तव मुखमिदं मन्मथरथं यमारुह्य द्रुह्यत् अवनिरथमर्केन्दुचरणौ महावीरो मारः प्रमथपतये सज्जितवते